नमस्कारः। ईपीजी पाठशालायां भवतां सुस्वागतम्। षष्ठाध्यायस्य शीर्षकः अस्ति मृच्छकटिकस्य नवम दशमाङ्कयोः प्रमुखानाम् अंशानां सप्रसंगं व्याख्या इति। अत्र पाठ्यांशतत्त्वानि सन्ति। नवमाङ्कः, दशमाङ्कः, पारिभाषिक शब्दावली च। भवद्भिः मृच्छकटिकस्य षष्ठे अध्याये पठितं प्रवहणस्य विपर्यय सम्बन्धिनी कथा। षष्ठ अंकस्य नामेव अस्ति प्रवहण विपर्ययः। तत्र प्रवहणयोः विपर्ययः भवति, परिवर्तनं भवति। स्थावरकस्य प्रवहणे उपविशति वसन्तसेना, वर्धमानकस्य प्रवहणे तिष्ठति आर्यकः। अनयोः परिणामः कः भवति? अग्रे सप्तमाङ्के आर्यकापहरणम्, अष्टमाङ्के च वसन्तसेना मूटनम्। अष्टमाङ्कस्य कथावस्तु इतः पूर्वमेव भवद्भिः पठितं। तत्र पुष्पकरण्डकजीर्णोद्यानं यदा वसन्तसेना गच्छति स्थावरकस्य प्रवहणे उपविश्य, तदा सकारः चेटं बिटं च कथयति वसन्तसेना मारय इति। यतो हि वसन्तसेना प्रणययाचनं सकारस्य न स्वीकरोति। सा मनसि अपि सकारस्य विषये प्रेम कर्तुं न विचारति। यतो हि तस्याः चित्तं तु चारुदत्ते एव लग्नं वर्तते। चारुदत्तं विहाय वसन्तसेना अन्यं जनं कमपि न इच्छति। सकारः बलात् तया सह प्रेम कर्तुम् इच्छति। सा पादप्रहारं सकारे करोति। यदा बिटः चेटश्च सकारस्य आज्ञां न पालयति, वसन्तसेनां मारयितुं तत्परौ न भवतः, तदा सकारः तौ पृथक्कृत्य स्वयमेव पुष्पकरण्डकजीर्ण उद्याने एकान्ते स्थाने वसन्तसेनां नीत्वा तस्याः कण्ठं निपीड्य मारयति। अनेन प्रकारेण वसन्तसेना मूर्छिता भवति। मूर्छितां वसन्तसेनां सः दुष्टः सकारः पत्रैः आच्छाद्य स्वयमेव व्यवहारलेखनार्थम् अधिकरणिकानां पार्श्वे गच्छति, न्यायालये गच्छति। न्यायालये गत्वा सः व्यवहारं लेखयति। केनचित् अर्थकल्यवर्तस्य कारणात् पुष्पकरण्डक उद्याने प्रवेश्य बाहुपाशबलात्कारेण वसन्तसेना मारिता, तस्याः शरीरं मूर्छितं शरीरं मृतं शरीरं तत्र पतितम् इति व्यवहारं लेखयति। अनेन प्रकारेण नवमाङ्कस्य नाम अस्ति व्यवहारः। तदनु दशमाङ्कः अस्ति। दशमाङ्कस्य नाम अस्ति संहारः। दशमाङ्के सर्वासां कथानां यावत्यः अपि कथा अत्र समायान्ति तासां सर्वासां संहारः भवति। अतएव तस्य नाम वर्तते संहारः। इदानीं भवन्तः षष्ठं पाठं पठितुं गच्छन्ति। षष्ठपाठे भवद्भिः श्रुता एव अत्र कीदृशी संरचना अस्य अध्यायस्य वर्तते। प्रथमम् अत्र किञ्चित् कथावस्तु संक्षेपरूपेण भवन्तः ज्ञास्यन्ति नवमाङ्कस्य। तदनु प्रसिद्धाः श्लोकाः अत्र दीयमानाः सन्ति। तेषां श्लोकानाम् अन्वयः, तदनु पदार्थाः, तदनु च व्याख्या, तदनन्तरं विशेषटिप्पणी अपि दीयते। अनेन प्रकारेण प्रमुखाः केचन श्लोकाः नवमाङ्कस्य, तदनन्तरं दशमाङ्कस्य च सन्ति। दशमाङ्के श्लोकानां व्याख्यानात् प्राक् दशमाङ्कस्यापि कथावस्तु अत्र प्रदर्शितमस्ति। अनेन प्रकारेण अस्मिन्नेव पाठे अस्य मृच्छकटिकस्य दशानाम् अङ्कानां सम्पन्नता भवति। अन्ते भरतवाक्यं भवति। अतः परं सप्तमे अष्टमे च अध्याये, सप्तमे अध्याये भवन्तः पठिष्यन्ति प्रमुखानां मृच्छकटिकस्य पात्राणां चित्रणं। दशमे च विशिष्टाः याः सूक्तयः सन्ति तासां विषये अष्टमे पाठे पठिष्यन्ति। इदानीं वयं षष्ठपाठस्य अध्ययनं करिष्यामः। भवतु मृच्छकटिकस्य नवमाङ्कस्य प्रमुखानाम् अंशानां सप्रसङ्गं व्याख्या। इतः पूर्वं भवद्भिः वसन्तसेना मोटनम् इति नामकस्य
अष्टम परिच्छेदस्य अध्ययनं कृतं यत्र वसन्तसेना संज्ञां लब्ध्वा भिक्षुकप्रदत्तं जलं पिबति। इदानीं नवमाङ्कस्य संक्षिप्तं कथावस्तु इत्थमस्ति। नवमाङ्कस्य नाम व्यवहारः इति अस्ति। अत्र सकारेण चारुदत्तोपरि आरोपितेषु अभियोगेषु विचारः प्रदर्शितः अस्ति। सकारः न्यायालयं गत्वा सूचनां ददाति यत् पुष्पकरण्डकजीर्णोद्याने वसन्तसेनायाः मृतशरीरं क्षिप्तमस्ति। सः तस्याः हननस्य आरोपं चारुदत्ते साधयितुं प्रयतते। न्यायाधिकारिणः वास्तविकं रहस्यं ज्ञातुं वसन्तसेनायाः मातरम् आह्वयन्ति। तदा ज्ञायते यद् वसन्तसेना चारुदत्तं मेलितुं गता अस्ति। एतत् श्रुत्वा न्यायाधिकरणिकः चारुदत्तम् आह्वयति। चारुदत्तः सम्भ्रान्तः सन् दुःखाधिक्यात् वसन्तसेनायाः सम्बन्धे स्पष्टम् उत्तरं दातुं न शक्नोति। अस्मिन्नेव समये चन्दनकेन अपमानितः वीरकः आगच्छति। प्रवहणे तिष्ठन्त्याः वसन्तसेनायाः विषये कथयति। वीरकः जीर्णोद्यानं प्रति प्रेष्यते। स बोधयति यत् तत्र काचित् मृतशरीरा स्त्री पतिता अस्ति इति। अस्मिन्नेव अन्तराले विदूषकः अपि वसन्तसेनायाः आभूषणम् आदाय न्यायालये समुपस्थितो भवति। सकार विदूषकयोर्मध्ये वादविवादः जायते। विदूषकः कथयति मस्तकं ते शतखण्डं करोमि। सकारः अपि कथयति चारुदत्तेन सह मम विवादो व्यवहारो वा तत् केन एषः कागपदशीर्षक मस्तकः मम शिरः शतखण्डं करोति। एवं प्रकारेण अन्योन्यं ताडयति। एकतः सकारः सक्रोधमुत्थाय ताडयति, अपरतः विदूषकः ताडयति। तस्मिन्नेव समये विदूषकस्य कक्षदेशात् आभरणानि पतन्ति। तानि गृहीत्वा सकारः कथयति प्रेक्षन्तां प्रेक्षन्ताम् आर्याः एते खलु तस्याः तपस्विन्यः अलङ्काराः। अस्य अर्थकल्यवर्तस्य कारणात् एषा चारुदत्तेन मारिता इति। चारुदत्तः एतत् तु स्वीकरोति यद् एते अलङ्काराः वसन्तसेनायाः सन्ति, परन्तु एतत् स्पष्टयितुं न शक्नोति यत् एते अलङ्काराः तस्य पार्श्वे कथम् आगताः इति। एताभिः सर्वाभिः घटनाभिः चारुदत्तस्य विरुद्धः अभियोगः सिद्धो भवति। न्यायाधिकरणिकः स्वकीयं निर्णयं राज्ञः पालकस्य पार्श्वे प्रेषयति यत् अयं हि पातकी विप्रो न बध्यो मनुरब्रवीत् राष्ट्राद् अस्मात्मनिर्वास्यो विभवै रक्षतैः सह। तथापि राजा पालकः चारुदत्ताय मृत्युदण्डं निर्धारयति। एतत् श्रुत्वा चारुदत्तः अत्यन्तं खिन्नो भवति। स्वकीयं पुत्रं रोषेण स्मरति। मैत्रेयं कथयति च सखे मैत्रेय गच्छ मदवचनात् अम्बाम् अपश्चिमम् अभिवादयस्व पुत्रं च मे रोषेण परिपालयस्व इति। एवं प्रकारेण नवमाङ्कस्य कथावस्तु सम्पन्नं भवति। अत्र श्लोकानां व्याख्या प्रमुखाः श्लोकाः इत्थं सन्ति। छन्नं कार्यमुपक्षिपन्ति पुरुषा न्यायेन दूरीकृतं स्वान् दोषान् कथयन्ति नाधिकरणे रागाभिभूताः स्वयं तैः पक्षापरपक्षवर्धितबलैर्दोषैर्नृपः स्पृश्यते संक्षेपादपवाद एव सुलभो द्रष्टुर्गुणो दूरतः। अस्य पद्यस्य अन्वयः ये कुपिताः न्यायेन दूरीकृताः अधिकरणे दोषम् उदाहरन्ति सन्तः छन्नमपि स्वान् दोषान् न कथयन्ति ते पक्षापरपक्षदोषसहिताः पापानि संकुर्वते ध्रुवं नष्टाः संक्षेपात् द्रष्टुः अपवादः एव सुलभः गुणः दूरतः इति। शब्दानाम् अर्थाः इत्थं सन्ति। पुरुषाः वादिनः प्रतिवादिनश्च न्यायेन नीत्या दूरीकृतं रहितं कार्यम् अभियोगविषयीभूतं वस्तु छन्नं साठ्यादिना आच्छादितम् उपक्षिपन्ति आवेदयन्ति स्वयं आत्मना रागाभिभूताः विषयासक्त्या आक्रांताः स्वान् स्वकीयान् दोषान् अपराधान् नैव कथयन्ति प्रकाशयन्ति पक्षापरपक्षवर्धितबलैः वादिप्रतिवादिपक्षाभ्यां वर्धितं बलं प्रामाण्यसाधकत्वं येषु तादृशैः तैः अन्यायाचरणादिसमुत्पन्नैः दोषैः अपराधैः
नृपः राजा स्पृश्यते स्पृष्टो भवति दुष्यत इति भावः। संक्षेपात् किम् अधिकवर्णनेन द्रष्टुः व्यवहारदर्शकस्य न्यायाधीशस्य अपवादः निन्दा एव सुलभः सुप्राप्तः गुणः यशः तु दूरतः एव अर्थात् दूर एव। अस्य पद्यस्य प्रसङ्गः विद्यते। प्रस्तुतमिदं पद्यं महाकविशूद्रकप्रणीतमृच्छकटिकप्रकरणस्य नवमाङ्कात् प्रगृहीतमस्ति। अत्र न्यायनिर्णये सहायकं श्रेष्ठिनं व्यवहारलेखकं कायस्थं च संबोधयन् अधिकरणिकः निर्णयकर्तुः निन्दाप्राप्तिहेतुं निर्दिशति। अधिकरणिकः कथयति अहो व्यवहारस्य पराधीनत्वात् परस्य मनसः वार्ता ज्ञातुं कठिना भवति, यद्वशात् निर्णयः अपि न्यायाधीशस्य कृते दुःसाध्यो भवति। वादिनः प्रतिवादिनश्च साक्ष्यादिना आच्छादितं न्यायरहितं च अभियोगविषयीभूतं वस्तु आवेदयन्। स्वयं निर्विवेकाः सन्तः न्यायालये आत्मीयान् अपराधान् नैव प्रकाशयन्ति, येन कारणेन वादिप्रतिवादिभिः वर्धितबलैः दोषैः राजा अपि दूषितो भवति। संक्षिप्तरूपेण इदमेव वक्तुं शक्यते यत् व्यवहारदर्शकस्य न्यायाधीशस्य लोके निन्दा तु अतीव सुलभा, यशः प्राप्तेः का कथा। अर्थात् मादृशानां निन्दा प्राप्तिरेव समाजे वर्तते इति महाकष्टम् इति भावं प्रतिपादयति। विशेषः प्रस्तुतपद्ये शार्दूलविक्रीडितं छन्दः। अधिकरणकस्य आशयः अस्ति यत् वादिप्रतिवादिनः सर्वे स्वचातुर्येण सत्यतां निगूह्य असत्यं वस्तु न्यायालये प्रकाशयन्ति। तेषां वार्ताभिरेव निर्णयः कर्तव्यो भवति। अतः समीचीनः निर्णयः न्यायाधीशानां कृते दुःसाध्यो भवति, यस्य फलं समाजे न्यायाधीशानां निन्दा एव भवति। अपरः श्लोकः शास्त्रज्ञः कपटानुसार कुशलो वक्ता न चक्रोधनः तुल्यो मित्रपरस्वकेषु चरितं दृष्ट्वैव दत्तोत्तरः क्लीवान् पालयिता शठान् व्यथयिता धर्म्यो न लोभान्वितो द्वारभावे परतत्त्वबद्धहृदयो राज्ञश्च कोपापः। अस्य पद्यस्य अन्वयः अस्ति शास्त्रज्ञः कपटानुसारकुशलः वक्ता न च क्रोधनः मित्रस्वपरकेषु तुल्यः चरितं दृष्ट्वा एव दत्तोत्तरः क्लीवान् पालयिता शठान् व्यथयिता धर्म्यः न लोभान्वितः द्वारभावे परतत्त्वबद्धहृदयः च राज्ञः कोपापः च। शब्दार्थः शास्त्रज्ञः न्यायादिशास्त्रस्य वेत्ता, कपटानुसारकुशलः कपटस्य आविष्करणे दक्षः, वक्ता वाग्मी, न च क्रोधनः नैव च क्रोधी, मित्रपरश्वकेषु मित्रेषु शत्रुषु आत्मीयेषु च तुल्यः, पक्षपातशून्यः, चरितं वादिप्रतिवादिनोः आचरणं दृष्ट्वा एव ज्ञात्वा एव दत्तोत्तरः, दत्तम् उत्तरं येन तथाभूतः क्लीबान् दुर्बलान् पालयिता रक्षकः, शठान् धूर्तान् व्यथयिता दण्डयिता, धर्म्यः धर्माचारी, न लोभान्वितः निर्लोभः, द्वारभावे उपायसत्त्वे परतत्त्वबद्ध हृदयैः परेषां वादि प्रभृतीनां यत् तत्त्वं याथार्थ्यं तत्र न्यायशक्तमनाः परतत्त्वबद्ध हृदयः परेषां वादि प्रभृतीनां यत् तत्त्वं याथार्थ्यं तत्र न्यायशक्तमनाः च तथा राज्ञः नृपस्य कोपापः कोपस्य शमयिता भवेत् अधिकरणिकः इति भावः। प्रसङ्गः प्रस्तुतमिदं पद्यं महाकविशूद्रकप्रणीतमृच्छकटिकप्रकरणस्य नवमाङ्कात् प्रगृहीतमस्ति। अत्र अधिकरणिकः स्वकर्तव्यत्वप्रसङ्गेन श्रेष्ठिकायस्थ उद्दिश्य अधिकरणिकलक्षणं प्रतिपादयति। न्यायाधीशः किं स्वरूपः भवेत् इति विषये सुन्दरं विवेचनं कुर्वन् अधिकरणिकः कथयति शास्त्राणां ज्ञाता, छलस्य आविष्करणे चतुरः, वाग्मी, क्रोधरहितः, मित्रेषु शत्रुषु आत्मीयेषु च पक्षपातशून्यः, वादिप्रतिवादिनोः
आचरणं दृष्ट्वा एव उत्तरं दाता, निर्बलानां पोषकः, धूर्तानां दण्डयिता, धर्माचरणवान्, लोभादिरहितः, उपायस्य सत्त्वे वादिप्रतिवादिनां याथार्थ्यं व्यासक्तहृदयः, राज्ञः क्रोधस्य शमयिता च, आदर्शः सर्वोत्कृष्टो वा अधिकरणिकः भवेत्। प्रस्तुतपद्ये शार्दूल विक्रीडितं छन्दः न्यायाधीशस्य उत्कृष्टं लक्षणमिदं भवितुं शक्नोति। यादृशं लक्षणम् अन्यत्र दुर्लभम् अस्ति। अपरः श्लोकः चिन्तासक्तनिमग्नमन्त्रिसलिलं दूतोर्मिशङ्खाकुलं पर्यन्तस्थितचारणक्रमकरं नागास्वहिंसाश्रयं नानावाशककङ्कपक्षिरुचिरं कायस्थसर्पास्पदं नीतिक्षुण्णतटञ्च राजकरणं हिंस्रैः समुद्रायते। अस्य पद्यस्य अन्वयः चिन्ताशक्तनिमग्नमन्त्रिसलिलं दूतोर्मिशङ्खाकुलं पर्यन्तस्थितचारणक्रमकरं नागास्वहिंसाश्रयं नानावाशककङ्कपक्षिरचितं कायस्थसर्पास्पदं नीतिक्षुण्णतटं च राजकरणं हिंस्रैः समुद्रायते। शब्दानाम् अर्थाः सन्ति चिन्तासक्तनिमग्नमन्त्रिसलिलं, चिन्तायाम् आसक्ताः अत एव निमग्नाः मन्त्रिणः एव सलिलानि यस्मिन् तादृशं दूतोर्मिशङ्खाकुलं, दूताः एव ऊर्मयः, शङ्खाश्च इति दूतोर्मिशङ्खाः, तैः आकुलं व्याप्तं तादृशं पर्यन्तस्थिति चारणक्रमकरं, पर्यन्तेषु स्थिताः चाराः एव नक्राः मकराश्च जलजन्तुविशेषाश्च यत्र तादृशं नागास्वहिंस्राश्रयं, नागाः गजाः अश्वाः च ते एव हिंस्राः क्रूरजन्तवः, तेषाम् आश्रयः तादृशं नानावाशककङ्कपक्षिरचितं, नानावाशकाः स्वाभीष्टसिद्ध्यर्थं शब्दं कुर्वाणाः वादिप्रतिवादिनः एव कङ्कपक्षिणः, तैः रुचिरं तादृशं कायस्थसर्पास्पदं, लेखनकर्मदक्षजातिविशेषोत्पन्नलोकाः एव सर्पाः, तेषाम् आश्रयस्थानं तादृशं नीतिः एव क्षुण्णतटं यस्य तादृशं च, तथा राजकरणं राज्ञः न्यायाधिकरणं हिंस्रैः स्वार्थसाधने हिंसाप्रैः समुद्रायते, समुद्रवद् आचरति। अस्य पद्यस्य प्रसङ्गः विद्यते। प्रस्तुतमिदं पद्यं महाकविशूद्रकप्रणीतमृच्छकटिकप्रकरणस्य नवमाङ्कात् प्रगृहीतमस्ति। अत्र अनेकविधानि अपशकुनानि अवलोक्य अतीव चिन्तितः चारुदत्तः समन्तात् अवलोकयन् अधिकरणमण्डपस्य परां श्रियं वर्णयति। अत्र विशेषरूपेण ध्यातव्यमस्ति यत् कविः चारुदत्तस्य मुखेन कथयति यत् न्यायालये प्रवेशः तथैव दुष्करः यथा समुद्रे। भङ्ग्यन्तरेण न्यायालयस्य दुष्टत्वं प्रतिपादयन् चारुदत्तः कथयति, अहो अधिकरणमण्डपस्य पराश्रीः इह हि चिन्तासंलग्नमन्त्रिणः एव जलानि सन्ति, यस्य तादृशं राजकरणं दृश्यते। परामर्शदातृत्वेन नियुक्ताः श्रेष्ठसदृशाः जनाः सन्ति इत्यर्थः। यद् अधिकरणं तरङ्गशङ्खसदृशदूतैः पूरितमस्ति, यत्र परितः अटन्तः गुप्तचराः एव नक्रमकरसदृशाः जलजन्तवः सन्ति, यत्र गजास्वरूपिणः भयङ्कराः हिंसकाः जन्तवः सन्ति, यत्र बहुभाषिणः वादिप्रतिवादिनः एव कङ्कपक्षिरूपेण वर्तमानाः सन्ति, यत्र कायस्थरूपसर्पाणां निवासः अस्ति, यत्र नीत्या एव तटं भग्नमस्ति, तादृशमिदं राजकरणं हिंसाशीले प्राणिभिः समुद्र इव आचरति। अत्र उपमारूपकालङ्कारयोः शङ्करः अस्ति। शार्दूलविक्रीडितं छन्दश्च यथा नदीभिः सागरतटं भग्नं क्रियते तथैव राजनीत्या मर्यादापि खण्ड्यते इति भावः। कङ्कपक्षी समुद्रतटे विचरति। अत्र न्यायालयस्य उपमा सागरेण सह प्रदर्शिता। यथा हिंस्रजन्तूनां सत्त्वात् समुद्रे प्रवेशः दुष्करः, तथैव श्रेष्ठन्यायालये अपि प्रवेशः दुष्करः इति श्लोकस्य भावः। अपरः श्लोकः विषसलिलतुलाग्निप्रार्थिते मे विचारे क्रकचमिह शरीरे वीक्ष्यदातव्यमद्य
अथ रिपुवचनाद्वा ब्राह्मणं मां निहंसि पतसि नरकमध्ये पुत्रपौत्रैः समेतः। अस्य पद्यस्य अन्वयः अस्ति विषसलिलतुलाग्निप्रार्थिते मे विचारे वीक्ष्य अद्य इह शरीरे क्रकचं दातव्यम्। अथ रिपुवचनाद्वा ब्राह्मणं मां निहंसि पुत्रपौत्रैः समेतः नरकमध्ये पतसि। शब्दार्थ विषसलिल तुलाग्नि प्रार्थिते अर्थात विषपान सलिल निमज्जन तुलारोहण वहनी प्रवेशन रूपादि द्रव्य साधनैः परीक्षितुम इष्टे मे मम चारुदत्तस्य विचारे व्यवहार निर्णये वीक्ष्य दिव्य परीक्षां दृष्ट्वा अद्य अधुना इह अस्मिन् शरीरे मम शरीरे क्रकचं करपत्रं दातव्यं दातुमुचितम्। दिव्य परीक्षां विना क्रकचेन मम शरीरच्छेदनं न समीचीनं स्यादित्यर्थः। अथ सम्यक् परीक्षाम् अकृत्वा रिपुवचनात् शत्रोः शकारस्य वचनात् वा एव मां निरपराधं ब्राह्मणं द्विजं निहंसि मारयसि चेत् तदा पुत्रपौत्रैः सुततत्सुतादिभिः समेतः संयुक्तः नरकमध्ये निरयान्तरे पतसि गमिष्यसि इति। प्रस्तुतमिदं पद्यं महाकवि शूद्रक विरचित मृच्छकटिकस्य नवमाङ्कात् प्रगृहीतमस्ति। भाविनं मृत्युं निश्चित्य चारुदत्तः अधिकरणिकं कथयति विचार्य मम शरीरे क्रकचं दातव्यम् अन्यथा निर्दोषस्य मम हननेन सपुत्रपौत्रः नरकमध्ये त्वं पतिष्यसि इति। चारुदत्तः कथयति हे मृत्युदण्डदायिन् मम व्यवहारनिर्णये विषादि दिव्यसाधनैः परीक्षायाः प्रार्थना मया निरन्तरं क्रियमाणा अस्ति। सम्यक्तया परीक्ष्य एव अद्य मम शरीरे करपत्रं दातुम् उचितमस्ति। दिव्य परीक्षां विना मम शरीरच्छेदनं न समीचीनं स्यात् इति जानीहि सम्यक् परीक्षाम् अकृत्वा शत्रोः शकारस्य वचनादेव निरपराधं मां ब्राह्मणं यदि त्वं मारयसि तर्हि पुत्र तत्पुत्रादिभिः सह नरकमध्ये त्वं पतिष्यसि इति निश्चितमेव उक्तमपि। मनुना अदण्ड्यान् दण्डयन् राजा दण्ड्याश्चैवाप्यदण्डयन् अयशो महदवाप्नोति नरकं चैव गच्छति। अतः निरपराधस्य मम वधेन अवश्यमेव तव नरकपातः भविष्यति इति भावः। विशेष रूपेण अत्र विचारणीयः बिन्दवः प्रस्तुतपद्ये काव्यलिङ्गालङ्कारः मालिनी छन्दश्च विषसलिलतुलाग्नि प्रभृति दिव्योपायानाम् अध्ययनाय याज्ञवल्क्यस्मृतेः पद्यानाम् अध्ययनम् आवश्यकम्। मृच्छकटिके इदानीं दशमाङ्कस्य प्रमुखानाम् अंशानां सप्रसङ्गं व्याख्या क्रियते। अतः प्राक् किञ्चित् कथावस्तु स्मार्यते। संहारनामकस्य दशमाङ्कस्य प्रारम्भे चाण्डालद्वयेन अनुगम्यमानस्य चारुदत्तस्य प्रवेशः अभवत्। अत्र अङ्के सर्वासां कथानाम् उपसंहारः भवति। एकतः वसन्तसेना वधूपदेन अलङ्कृता भवति, अपरतः राजानं पालकं हत्वा आर्यकः उज्जयिनीराज्यस्य स्वामी भवति। प्रथमदृश्ये चाण्डालौ चारुदत्तं वधस्थानं नयन्तौ दृश्यते। चारुदत्तः मृत्युदण्डस्य वेशभूषया सज्जितः तं द्रष्टुं जनसम्मर्दः एकत्रितः। सर्वे जनाः अतीव दुःखिनः भवन्ति। अस्मिन्नेव समये सकारस्य सेवकः स्थावरकः कारागारात् कूर्दयित्वा धावन् चाण्डालयोः पार्श्वे समायाति। कथयति च वसन्तसेना सकारेण मारिता न चारुदत्तेन इति। अत्रैव सकारोऽपि स्थावरकम् अन्विष्यन् तत्र आयाति। स स्थावरकं मिथ्याभाषणं साधयति। जनसम्मर्दम् अवलोक्य वसन्तसेना तस्य कारणं पृच्छति। अस्मिन्नेव समये चारुदत्तवधस्य चाण्डालमुखेन अन्तिमा घोषणा भवति। तां श्रुत्वा वसन्तसेना भिक्षुश्च तत्र समायातः। वसन्तसेना कथयति अहमेव सा भागिनी अस्मि यस्याः कारणेन आर्यचारुदत्तः मृत्युदण्डस्य भाजनं भवति। वसन्तसेनां दृष्ट्वा चारुदत्तः प्रसन्नो भवति। अस्मिन्नेव समये चाण्डालौ राज्ञः पालकस्य पार्श्वे वसन्तसेना जीविता अस्ति इति सूचनां दातुं गच्छतः। सकारः जीवितां वसन्तसेनां दृष्ट्वा सम्भ्रान्तो भवति। तृतीयदृश्ये सर्विलकस्य प्रवेशो भवति। सः सूचयति यत् आर्यकेण राजा पालकः मारितः। सः स्वकीयं राज्ञश्च परिचयं दत्त्वा कुशवतीनगर्याः राज्यस्वीकाराय चारुदत्तं प्रार्थयते। तस्मिन्नेव समये सकारं बद्ध्वा केचन जनाः तं चारुदत्तस्य पार्श्वे आनयन्ति। ते सर्विलकं मृत्युदण्डभाजनं कर्तुमिच्छन्ति, परन्तु चारुदत्तः
तम क्षमापात्रं करोति। चतुर्थे दृश्ये चारुदत्त मृत्युदंड समाचारात् खिन्ना तदीया धर्मपत्नी धूता अग्नौ प्रवेष्टुम् इच्छति। तदा चारुदत्तः तत्र आगत्य वदति। तस्य वाणीं श्रुत्वा परिचीय च धूता प्रसन्ना भवति। वसन्तसेना धूता च परस्परम् आलिङ्गनं कुरुतः। अस्मिन्नेव समये शर्विलकः वसन्तसेनां कथयति यद् राज्ञा आर्यकेण त्वं वधूपदेन अलङ्कृतासि। भरतवाक्येन सह प्रकरणस्य दशमाङ्कः सम्पन्नतामेति। अस्य अङ्कस्य श्लोकानां व्याख्या इत्थमस्ति। श्लोकः मखशतपरिपूतं गोत्रमुद्भासितं मे सदसि निबिड चैत्य ब्रह्मघोषैः पुरस्तात् मम मरणदशायां वर्तमानस्य पापैस्तदसदृशमनुष्यैर्घुष्यते घोषणायाम्। अन्वयः पुरस्तात् मे मखशतपरिपूतं गोत्रं सदसि निबिड चैत्य ब्रह्मघोषैः उद्भासितं मरणदशायां वर्तमानस्य मम तत्पापैः असदृशमनुष्यैः घोषणायां घुष्यते। शब्दार्थः पुरस्तात् पूर्वस्मिन् काले मे मम चारुदत्तस्य मखशतपूरितं यज्ञशतैः पवित्रीकृतं गोत्रं यत्कुलं सदसि सभास्थले निबिड चैत्य ब्रह्मघोषैः निबिडानि निमन्त्रितजनसङ्कुलानि यानि चैत्यानि यज्ञानुष्ठानादि स्थानानि तेषु ये ब्रह्मघोषाः वेदमन्त्राणामुच्चारणानि तैः उद्भासितं प्रकाशितम् आसीत् इति शेषः। साम्प्रतं मरणदशायां मरणावस्थायां वर्तमानस्य विद्यमानस्य मम चारुदत्तस्य तत् लोकप्रसिद्धं पवित्रकुलं पापैः पापकर्मपरायणैः असदृशमनुष्यैः नीचैः चाण्डालैः घोषणायां घोषणास्थले घुष्यते उच्चस्वरेण कथ्यते। प्रसङ्गः प्रस्तुतमिदं पद्यं महाकविशूद्रकविरचितस्य मृच्छकटिकप्रकरणस्य दशमाङ्कात् प्रगृहीतमस्ति। अत्र घोषणास्थले चाण्डालानां शृणुत आर्याः शृणुत एष सार्थवाह विनयदत्तस्य नप्ता सागरदत्तस्य पुत्रक आर्यचारुदत्तो नाम एतेन किल अकार्यकारिणा गणिका वसन्तसेना अर्थकल्यवर्तस्य कारणात् शून्यं पुष्पकरण्डक जीर्णोद्यानं प्रवेश्य बाहुपाशबलात्कारेण मारिता इति एतादृशानि वचनानि आकर्ण्य स्वपूर्वजानां कीर्त्यादिकं संस्मृत्य विषादं प्रकटयन् सनिर्वेदम् आत्मगतत्वेन चारुदत्तः कथयति। पूर्वकाले मम चारुदत्तस्य शतयज्ञानुष्ठानैः पवित्रितं यत् कुलं सभास्थलेषु आमन्त्रितजनसङ्कुलितयज्ञस्थानेषु वेदमन्त्रोच्चारणैः प्रकाशितं भवति स्म। मरणावस्थायां विद्यमानस्य मम तदेव कुलं पापकर्मपरायणैः नीचैः चाण्डालैः घोषणास्थले उच्चस्वरेण कथ्यते। अर्थात पूर्वजाचरितैः मम कुलस्य कियन् महत्त्वमासीत् साम्प्रतम् इमे नीचाः केन प्रकारेण कलुषीकृत्य उच्चारयन्ति इत्ययं महान् अनर्थः। प्रस्तुतपद्ये ब्रह्मघोषणायाः मृत्युघोषणायाश्च विपरीतधर्मयोः एकत्र वर्णनात् अत्र विषमालङ्कारः। प्रस्तुतपद्ये मालिनी छन्दः। अपरः श्लोकः अमीहि वस्त्रान्तनिरुद्धवक्त्राः प्रयान्ति मे दूरतरं वयस्याः परोपि बन्धुः सुखसंस्थितस्य मित्रं न कश्चित् विषमस्थितस्य। अस्य पद्यस्य अन्वयः अमी मे वयस्याः वस्त्रान्त निरुद्धवक्त्राः दूरतरं प्रयान्ति सुखसंस्थितस्य परः अपि बन्धुः विषमस्थितस्य कश्चित् मित्रं न। शब्दार्थः अमी किञ्चित् दूरे परिदृश्यमानाः मे मम चारुदत्तस्य वयस्याः मित्राणि वस्त्रान्तनिरुद्धवक्त्राः वस्त्राञ्चलेन निरुद्धानि आच्छादितानि वक्त्राणि आननानि यैः ते तादृशाः सन्तः दूरतरम् अतिदूरं प्रयान्ति गच्छन्ति हि निश्चितं सुखसंस्थितस्य सुखे आनन्दे सम्पत्तौ वा संस्थितस्य वर्तमानस्य दिनस्य परः अन्यः अपि बन्धुः स्वजनः भवति इति भावः। किन्तु विषमस्थितस्य विपत्तौ स्थितस्य कश्चित् स्वजनः अपि मित्रं सुहृत् नैव। प्रसङ्गः प्रस्तुतमिदं पद्यं महाकविशूद्रकविरचितमृच्छकटिकप्रकरणस्य दशमाङ्कात् प्रगृहीतमस्ति। अत्र कविः चारुदत्तस्य माध्यमेन कथयति यत् दुःखे निमग्नजनस्य कोऽपि मित्रं नैव भवति इति। चारुदत्तः कथयति संसारे सर्वे जनाः सम्पत्तौ सत्यामे अनुयायिनः भवन्ति परञ्च आपत्तौ केचन एव किञ्चित् दूरे दृश्यमानाः मम वयस्याः वस्त्राञ्चलनिरुद्धमुखाः दूरं गच्छन्ति। तेषां मनसि शङ्का अस्ति यत् सति साक्षात्कारे
पूर्वकालस्य उपकर्ता चारुदत्तः कदाचित् साहाय्यं प्रार्थयेत इति। सुखावस्थायां वर्तमानस्य जनस्य अपरिचितः अपि उपकर्ता भवति, किन्तु विपत्तौ स्थितस्य जनस्य कश्चित् मित्रं न भवति। अर्थात् इदानीं दुःखं गतस्य मम न कश्चित् सहायकः दृश्यते इति भावः। प्रस्तुतपद्ये अर्थान्तरन्यासः अलङ्कारः उपजातिः छन्दश्च तस्य च लक्षणं स्यादिन्द्रवज्रा यदि तौ जगौगः उपेन्द्रवज्रा जतजास्ततौ गौ अनन्तरोदिरितलक्ष्मभाजौ पादौ यदीया उपजातयस्ताः। अपरः श्लोकः प्राप्तोऽहं व्यसनकृशां दशाम् अनार्या यत्रेदं फलमपि जीवितावसानम् एषा च व्यथयति घोषणा मनो मे श्रोतव्यं यदिदमसौ मया हतेति। अन्वयः अहं व्यसनकृशाम् अनार्यां दशां प्राप्तः यत्र इदं जीवितावसानं फलमपि एषा च घोषणा मे मनः व्यथयति यत् इदं श्रोतव्यम् असौ मया हता इति। शब्दार्थः अहं चारुदत्तः व्यसनेनो विपत्या कृशां दुर्बलाम् अनार्यां साधुजनविगर्हितां निन्दनीयां दशाम् अवस्थां प्राप्तः गतः यत्र यस्यां दशायाम् इदं शीघ्रमेव अनुभूयमानं जीवितावसानं जीवितस्य जीवनस्य अवसानं समाप्तिरेव फलं परिणामः अपि अस्तीति भावः। एषा च इयं श्रूयमाणा च घोषणा उद्घोषः मे मम मनः चेतः व्यथयति भृशं पीडयति यत् इदम् एतत् श्रोतव्यम् आकर्णनीयं यत् असौ एषा मम हृदयस्था वसन्तसेना मया चारुदत्तेन हता मारिता इति। प्रसङ्गः प्रस्तुतमिदं पद्यं महाकविशूद्रकविरचितस्य मृच्छकटिकप्रकरणस्य दशमाङ्कात् प्रगृहीतमस्ति। अत्र चारुदत्तः वसन्तसेना अनेन चारुदत्तेन हता इति श्रुत्वा स्वशोचनीयदशया व्यथितो भवति। व्याख्या अहं विपत्तिकृशां निन्दनीयां दशां प्राप्तः अस्मि यतो हि ममोपरि वसन्तसेना हननारोपः दुष्टैः पातितः। अस्याः दशायाः फलं जीवनसमाप्तिरस्ति। इयं घोषणा मम मनः अत्यन्तं व्यथयति यदिदं श्रोतव्यं भवति असौ वसन्तसेना मया मारिता इति। प्रस्तुत पद्ये प्रहर्षिणी छन्दः अस्य च लक्षणं त्यासाभिर्मनजरगाः प्रहर्षणीयं क्षीरिण्यः सन्तु गावो भवतु वसुमती सर्वसम्पन्नसस्या पर्जन्यः कालवर्षी सकलजनमनोनन्दिनो वान्तु वाताः मोदन्तां जन्मभाजः सततमभिमता ब्राह्मणाः सन्तु सन्तः श्रीमन्तः पान्तु पृथ्वीं प्रशमितरिपवो धर्मनिष्ठाश्च भूयाः। मृच्छकटिकस्य इदं भरतवाक्यमस्ति। अतीव सरलमिदं पद्यम्। अस्य अन्वयः गावः क्षीरिण्यः सन्तु वसुमती सर्वसम्पन्नसस्या भवतु पर्जन्यः कालवर्षी सकलजनमनोनन्दिनः वाताः वान्तु जन्मभाजः मोदन्तां ब्राह्मणाः सततम् अभिमताः सन्तः सन्तु श्रीमन्तः प्रशमितरिपवः च धर्मनिष्ठाः भूपाः पृथिवीं पान्तु। शब्दानाम् अर्थाः गावः धेनवः क्षीरिण्यः प्रशस्तक्षीरयुक्ताः सन्तु भवन्तु वसुमती वसुन्धरा सर्वसम्पन्नसस्या समृद्धानि सस्यानि धान्यादीनि यस्यां तादृशी भवतु अस्तु। पर्जन्यः मेघः कालवर्षी यथा समयं जलदाता सकलजनमनोनन्दिनः सर्वजनहृदयरञ्जकाः वाताः वायवः वान्तु प्रवहन्तु जन्मभाजः देहधारिणः मोदन्तां हर्षं प्राप्नुवन्तु ब्राह्मणाः विप्राः सततं निरन्तरम् अभिमताः सर्वजनैः अभिनन्दिताः सन्तः सज्जनाः सन्तु भवन्तु। श्रीमन्तः लक्ष्मीसम्पन्नाः प्रशमितरिपवः विनाशितशत्रवः च तथा धर्मनिष्ठाः धर्मपरायणाः भूपाः राजानः पृथिवीं वसुधां पान्तु रक्षन्तु। प्रस्तुतमिदं पद्यं महाकविशूद्रकविरचितस्य मृच्छकटिकप्रकरणस्य दशमाङ्कात् प्रगृहीतमस्ति। अत्र मृच्छकटिकप्रकरणस्य अङ्गभूतं भरतवाक्यं वर्णितमस्ति। अत्र सर्वजनकल्याणभावना प्रकटिता अस्ति। नाटकादेः समाप्तौ नटः स्वभूमिकां विहाय भरतस्य रूपं धृत्वा मङ्गलवाक्यं कथयति। अत्र परिसङ्ख्यालङ्कारः सर्गधरा छन्दश्च। मृच्छकटिकस्य नवम दशमाङ्कयोः प्रयुक्तानां
प्रमुख पारिभाषिक शब्दानां व्याख्या इत्थमस्ति। शोधनकः न्यायालयस्य सम्मार्जकः, अधिकरणिकः न्यायाधीशः, श्रेष्ठी न्यायनिर्णये सहायकः, कायस्थः व्यवहारलेखकः, चाण्डालः शूलारोपकः, धूता चारुदत्तस्य धर्मपत्नी, अपवादः निन्दा, पक्षापरपक्षौ वादिप्रतिवादिनौ। क्लीबः इत्यस्य अर्थः भवति क्लीबं नपुंसके षण्ढे वाच्यलिङ्गम् अविक्रमे इत्यमरः। भवद्भिः मृच्छकटिकस्य षड् पाठाः पठिताः, इदानीमेव षष्ठः पाठः पठितः, यस्य नाम अस्ति मृच्छकटिकस्य नवम दशमाङ्कयोः प्रमुखानाम् अंशानां सप्रसङ्गं व्याख्या इति। अत्र भवद्भिः दृष्टं नवमाङ्कस्य नाम आसीत् व्यवहारः। तत्र सकारः पापकर्मायः वर्तते। सः कीदृशं क्रूरं कर्म करोति, सः स्वयमेव बलात् चेटं बिटं च कथयति, वसन्तसेनां मारयति। चेटः दयालुस्वभावः, तथैव बिटश्च। तौ द्वावेव एतादृशं क्रूरं कर्म कर्तुं समर्थौ न भवतः। तयोः दयाभावः अस्ति, परन्तु सकारः एतादृशः नास्ति। सकारः एतादृशं पापकर्म करोत्येव। सः पुष्पकरण्डकोद्याने एकान्ते स्थाने वसन्तसेनां नीत्वा बाहुपाशबलात्कारेण कण्ठं गृहीत्वा तां मारयति। मूर्छितां वसन्तसेनां मृतप्रायां वसन्तसेनां पत्रैः आच्छादयति च। एतादृशं पापकर्म सः करोति। अष्टादशपुराणेषु व्यासस्य वचनद्वयं परोपकारः पुण्याय पापाय परपीडनं। परपीडनकर्मणि सकारः अति दक्षः अस्ति, तस्य धर्मः एव परपीडनम्। एतादृशं क्रूरं कर्म करोति, तस्य फलमपि स्वयमेव प्राप्नोति। चारुदत्तः परोपकारी अस्ति, परोपकारः पुण्याय भवति। यत् पुण्यं चारुदत्तेन प्राप्तं सत्यामपि विपत्तौ, एतादृशी विपत्तिः चारुदत्तेन दृष्टा, तथापि चारुदत्तः कदापि क्रूरं कर्म पापकर्म न करोति स्म। अस्य फलमपि जातं। चारुदत्तः सर्वथा सुरक्षितः। सकारः न्यायालये गत्वा व्यवहारं लेखयति। वसन्तसेनावधस्य आरोपं चारुदत्ते पातयति, परन्तु अन्ते किं जातं? सत्यमेव जयते। यत् सत्यं भवति तस्यैव जयः भवति। यतो धर्मः ततो जयः। चारुदत्तः धर्मानुरागी, सकारः पापकर्मा। येन यादृशं कर्म कृतं तेन तादृशमेव फलम् उपभोक्तं। सकारेण यत् कर्म कृतं सकारेण तादृशं फलम् उपभोक्तं। चारुदत्तेन यत् कर्म कृतं तत् चारुदत्तेन भुक्तम् इति भवद्भिः अत्र दृष्टं। नाट्यस्य प्रकरणस्य च वा मर्यादा अस्ति। नाट्यस्य अन्ते भरतवाक्यं पठ्यते सूत्रधारादिभिः। भरतवाक्ये राष्ट्रकल्याणभावना निहिता भवति। कीदृशं भव्यम् अत्र भरतवाक्यं पठितं भवद्भिः श्रुतं। क्षीरिण्यः सन्तु गावः, गावः क्षीरिण्यः क्षीरवत्यः सन्तु, पृथ्वी शस्यश्यामला भवतु इत्यादि रूपेण राष्ट्रकल्याणस्य भावना अत्र काव्यनीता। सर्वत्रैव अस्माकं शास्त्रेषु येपि काव्यग्रन्थाः नाट्यग्रन्थाः, विशेषतः नाट्यग्रन्थाः येपि सन्ति तेषाम् अन्ते भरतवाक्यं भवति। तर्हि भरतवाक्यानां यदि अध्ययनं क्रियते तर्हि सर्वत्र एवमेव अस्माभिः उपलभ्येत तत्र राष्ट्रकल्याणभावना भवत्येव। अनेन प्रकारेण अत्र भवद्भिः नवदशमाङ्कयोः प्रमुखानाम् अंशानाम् अध्ययनं कृतम्। इदानीम् अयम् अङ्कः सम्पन्नताम् एति इति कृत्वा विरम्यते। धन्यवादः।